गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगदपितरौ वन्दे पार्वती परमेश्वरौ। चित्रं वरदरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्नसंशयाः। 7-3-12-1, 7-3-12-1, 33ஆம் பஞ்சாதி. கோபால் சார் சொல்றேளா? கோபால் சார். என்னையா சொன்னார்? நம்ம சொல்றோமா? ஓ சரி சரி. ஓம் भूतं भव्यं भविष्यद्वषट् स्वाहा नमऋक्सामयजुर्वषट् स्वाहा नमो गायत्र्ये त्रिष्टुप् वषट् स्वाहा नमः पृथिव्यन्तरिक्षं द्यौर्वषट् स्वाहा नमोऽग्निर्वायुः सूर्यो वषट् स्वाहा नमः प्राणो व्यानोपानो वषट् स्वाहा नमोऽन्नं कृषिर्वृष्टिर्वषट् स्वाहा नमः पिता पुत्रः पौत्रो वषट् स्वाहा नमो भूर्भुवः सुवर्वषट् स्वाहा नमः। भूतं भव्यं भविष्यद्वषट् स्वाहा नमऋक्सामयजुर्वषट् स्वाहा नमो गायत्री त्रिष्टुप् जगती वषट् स्वाहा नमः पृथिव्यन्तरिक्षं द्यौर्वषट् स्वाहा नमोऽग्निर्वायुः सूर्यो वषट् स्वाहा नमः प्राणो व्यानोपानो वषट् स्वाहा नमोऽन्नं कृषिर्वृष्टिर्वषट् स्वाहा नमः पिता पुत्रः पौत्रो वषट् स्वाहा नमो भूर्भुवः सुवर्वषट् स्वाहा नमः। भूतं भव्यं भविष्यद्वषट् स्वाहा नमऋक्सामयजुर्वषट् स्वाहा नमो गायत्री त्रिष्टुप् जगती वषट् स्वाहा नमः पृथिव्यन्तरिक्षं द्यौर्वषट् स्वाहा नमोऽग्निर्वायुः सूर्यो वषट् स्वाहा नमः प्राणो व्यानोपानो वषट् स्वाहा नमोऽन्नं कृषिर्वृष्टिर्वषट् स्वाहा नमः पिता पुत्रः पौत्रो वषट् स्वाहा नमो भूर्भुवः सुवर्वषट् स्वाहा नमः। भुवश्चत्वारि च भुवश्चत्वारि च भुवश्चत्वारि च। आमे गृहा भवन्त्वा प्रजाम आमा यज्ञो विशतु वीर्यावान् आपो देवीर्यज्ञिया मा विशन्तु सहस्रस्य मा भूमा मा प्रहासीत्। आमे ग्रहो भवत्वा पुरोरुक्स्तुतशस्त्रे मा विशतागं समीची। आदित्या रुद्रावसवो मे सदस्या सहस्रस्य मा भूमा मा प्रहासीत्। आमा अग्निष्टोमो विशतोक्षश्चातिरात्रो मा विशत्वापि शर्वरः। तिरो अह्नियामासुहुता आविशन्तु सहस्रस्य मा भूमा मा प्रहासीत्। आमे गृहा भवन्त्वा प्रजाम आमा यज्ञो विशतु वीर्यावान् आपो देवीर्यज्ञिया मा विशन्तु सहस्रस्य मा भूमा मा प्रहासीत्। आमे ग्रहो भवत्वा पुरोरुक्स्तुतशस्त्रे मा विशतागं समीची। आदि என்ன சொன்னலா? இல்லை, சொல்லுங்கள். आदित्या रुद्रा वसवो मे सदस्या सहस्रस्य मा भूमा मा प्रहासीत्। आमाग्निष्टोमो विशतूभ्यश्चादिरात्रो मा विशत्वापि शर्वरः। तिरो अन्या मा सुकृता आविशन्तु सहस्रस्य मा भूमा मा प्रहासीत्। आमे गृहा भवन्त्वा प्रजाम आमा यज्ञो विशतु वीर्यावान्। आपो देवीर्यज्ञिया मा विशन्तु सहस्रस्य मा भूमा मा प्रहासीत्। आमे ग्रहो भवत्वा पुरोरुक्स्तुतशस्त्रे मा विशतागं समीची। आदित्या रुद्रा वसवो मे सदस्या सहस्रस्य मा भूमा मा प्रहासीत्। आमाग्निष्टोमो विशतूभ्यश्चातिरात्रो मा विशत्वापि शर्वरः। तिरो अन्यमासु कुता विशन्तु सहस्रस्य मा भूमा मा प्रहासीत्। अग्निष्टोमो विशत्वष्टादश च। अग्निष्टोमो विशत्वष्टादश च। अग्निष्टोमो विशत्वष्टादश च। अग्निना तपोन्वभवद् आचा ब्रह्ममणिना रूपाणीन्द्रेण देवान् वातेन प्राणान् सूर्येण त्यान् चन्द्रमसा नक्षत्राणि यमेन पितॄन् राज्ञा मनुष्यान् फलेन नादेयान जगरेण सर्पान् व्याघ्रेणारण्यान् पशून् पतत्रिणो वृष्णाश्वानृषभेण गाभस्तेनाजा वृष्टिना वीर्व्रीहिणान्नानि यवेनौषधीर्न्यक्रोधेन वनस्पतीनुदुम्बरेणोर्जङ्गायत्र्या छन्दागुंसि त्रिवृता स्तोमान् ब्राह्मणेन वाचम्। अग्निना तपोन्वभवद्वाचा ब्रह्ममणिना रूपाणीन्द्रेण देवान् वातेन प्राणान् सूर्येण ध्यान् चन्द्रमसा नक्षत्राणि यमेन पितॄन् राज्ञा मनुष्यान् फलेन नादेयान जगरेण सर्पान् व्याघ्रेणारण्यान् पशून् चेनेन पतत्रिणो वृष्णाश्वान् ऋषभेन गाभस्तेनाजा वृष्णिना वीर्व्रीहिणान्नानियवेनौषधीर्न्यग्रोधेन वनस्पतीनुदुम्बरेणोर्जङ्गायत्र्या छन्दागुंसि त्रिवृता स्तोमान् ब्राह्मणेन वाचम्। अग्निना तपोन्वभवद्वाचा ब्रह्ममणिना रूपाणीन्द्रेण देवान् वातेन प्राणान् सूर्येण ध्यान् चन्द्रमसा नक्षत्राणि यमेन पितॄन् राज्ञा मनुष्यान् फलेन नादेयान जगरेण सर्पान् व्याघ्रेणारण्यान् पशून् पतत्रिणो वृष्णाश्वान् ऋषभेण गाभस्तेनाजा वृष्णिना वीर्व्रीहिणान्नानि यवेनौषधीर्न्यग्रोधेन वनस्पतीनुदुम्बरेणोर्जङ्गायत्र्या छन्दागुंसि त्रिवृता स्तोमान् ब्राह्मणेन वाचम्। ब्राह्मणेनैकञ्च। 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 स्वाहाधिमाधीताय स्वाहा स्वाहाधीतं मनसे स्वाहा स्वाहा मनः प्रजापतये स्वाहा काय स्वाहा कस्मै स्वाहा कतमस्मै स्वाहादित्यै स्वाहादित्यै मह्यै स्वाहादित्यै सुमृडीकायै स्वाहा सरस्वत्यै स्वाहा सरस्वत्यै बृहत्यै स्वाहा सरस्वत्यै पावकायै स्वाहा पूष्णे स्वाहा पूष्णे प्रपथ्याय स्वाहा पूष्णे नरन्धिषाय स्वाहा त्वष्ट्रे स्वाहा त्वष्ट्रे तुरीपाय स्वाहा त्वष्ट्रे पुरुरूपाय स्वाहा विष्णवे स्वाहा विष्णवे निखुर्यपाय स्वाहा विष्णवे निभूयपाय स्वाहा सर्वस्मै स्वाहा। स्वाहादिमाधीताय स्वाहा स्वाहादीतं मनसे स्वाहा स्वाहा मनः प्रजापतये स्वाहा काय स्वाहा कस्मै स्वाहा कतमस्मै स्वाहा दिव्यै स्वाहादित्यै मह्यै स्वाहादित्यै सुमृडीकायै स्वाहा सरस्वत्यै स्वाहा सरस्वत्यै बृहत्यै स्वाहा सरस्वत्यै पावकायै स्वाहा पूष्णे प्रपद्याय स्वाहा पूष्णे नरन्धिषाय स्वाहा त्वष्ट्रे दुरीपाय स्वाहा त्वष्ट्रे पुरुरूपाय स्वाहा विष्णवे निखुर्यपाय स्वाहा विष्णवे निभूयपाय स्वाहा सर्वस्मै स्वाहा स्वाहादिमाधीताय स्वाहा स्वाहादीतं मनसे स्वाहा स्वाहा मनः प्रजापतये स्वाहा काय स्वाहा कस्मै स्वाहा कतमस्मै स्वाहा दिव्यै स्वाहादित्यै मह्यै स्वाहादित्यै सुमृडीकायै स्वाहा सरस्वत्यै बृहत्यै स्वाहा सरस्वत्यै पावकायै स्वाहा पूष्णे प्रपद्याय स्वाहा पूष्णे नरन्दिषाय स्वाहा त्वष्ट्रे दुरीपाय स्वाहा त्वष्ट्रे पुरुरूपाय स्वाहा विष्णवे निखुर्यपाय स्वाहा विष्णवे निभूयपाय स्वाहा सर्वस्मै स्वाहा पुरुरूपाय स्वाहा दश च पुरुरूपाय स्वाहा दश च पुरुरूपाय स्वाहा दश च दध्य स्वाहा हनोऽभ्याग स्वाहोष्टाभ्याग स्वाहा मुखाय स्वाहा नासिकाभ्याग स्वाहा क्षीभ्याग स्वाहा कर्णाभ्याग स्वाहा पार इक्षवो वार्येभ्यः पक्ष्मभ्यः स्वाहा वार इक्षवः पार्येभ्यः पक्ष्मभ्यः स्वाहा शीर्ष्णे स्वाहा भ्रूभ्याग स्वाहा ललाटाय स्वाहा मूर्ध्ने स्वाहा मस्तिष्काय स्वाहा केशेभ्यः स्वाहा वहाय स्वाहा ग्रीवाभ्यः स्वाहा स्कन्धेभ्यः स्वाहा कीकसाभ्यः स्वाहा पृष्ठेभ्यः स्वाहा पाजस्याय स्वाहा पार्श्वाभ्याग स्वाहा दध्य स्वाहा हनोभ्याग स्वाहोष्ठाभ्याग स्वाहा मुखाय स्वाहा नासिकाभ्याग स्वाहा क्षीभ्याग स्वाहा कर्णाभ्याग स्वाहा पार इक्षवो वार्येभ्यः पक्ष्मभ्यः स्वाहा वार इक्षवः पार्येभ्यः पक्ष्मभ्यः स्वाहा शीर्ष्णे स्वाहा भ्रूभ्याग स्वाहा ललाटाय स्वाहा मूर्ध्ने स्वाहा मस्तिष्काय स्वाहा केशेभ्यः स्वाहा वहाय स्वाहा ग्रीवाभ्यः स्वाहा स्कन्धेभ्यः स्वाहा कीकसाभ्यः स्वाहा पृष्ठेभ्यः स्वाहा पाजस्याय स्वाहा पार्श्वाभ्याग स्वाहा दध्य स्वाहा हनोभ्याग स्वाहोष्ठाभ्याग स्वाहा मुखाय स्वाहा नासिकाभ्याग स्वाहा क्षीभ्याग स्वाहा कर्णाभ्याग स्वाहा पार इक्षवो वार्येभ्यः पक्ष्मभ्यः स्वाहा वार इक्षवः पार्येभ्यः पक्ष्मभ्यः स्वाहा शीर्ष्णे स्वाहा भ्रूभ्याग स्वाहा ललाटाय स्वाहा मूर्ध्ने स्वाहा मस्तिष्काय स्वाहा केशेभ्यः स्वाहा वहाय स्वाहा ग्रीवाभ्यः स्वाहा स्कन्धेभ्यः स्वाहा कीकसाभ्यः स्वाहा पृष्ठेभ्यः स्वाहा पाजस्याय स्वाहा पार्श्वाभ्याग स्वाहा। अगंसाभ्यागस्वाहा दोषभ्यागस्वाहा बाहुभ्यागस्वाहा जङ्घाभ्यागस्वाहा श्रोणीभ्यागस्वाहोरुभ्यागस्वाहा आष्टिवद्भ्यागस्वाहा जङ्घाभ्यागस्वाहा भसदे स्वाहा शिखण्डेभ्यः स्वाहा वालधानाय स्वाहाण्डाभ्यागस्वाहा शेपाय स्वाहा रेतसे स्वाहा प्रजाभ्यः स्वाहा प्रजननाय स्वाहा पद्भ्यः स्वाहा शफेभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मागंसाय स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा मज्जभ्यः स्वाहाङ्गेभ्यः स्वाहात्मने स्वाहा सर्वस्मै स्वाहा। अगंसाभ्यागस्वाहा दोषभ्यागस्वाहा बाहुभ्यागस्वाहा जङ्घाभ्यागस्वाहा श्रोणीभ्यागस्वाहोरुभ्यागस्वाहा आष्ठीवद्भ्यागस्वाहा जङ्घाभ्यागस्वाहा भसदे स्वाहा शिखण्डेभ्यः स्वाहा बालधानाय स्वाहाण्डाभ्यागस्वाहा क्षेपाय स्वाहा रेतसे स्वाहा प्रजाभ्यः स्वाहा प्रजननाय स्वाहा पद्भ्यः स्वाहा शफेभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मागंसाय स्वाहा स्नावभ्यः स्वाहा स्थभ्यः स्वाहा मज्जभ्यः स्वाहाङ्गेभ्यः स्वाहात्मने स्वाहा सर्वस्मै स्वाहा। अगंसाभ्यागस्वाहा दोषभ्यागस्वाहा बाहुभ्यागस्वाहा जङ्घाभ्यागस्वाहा श्रोणीभ्यागस्वाहोरुभ्यागस्वाहा अष्टीवद्भ्यागस्वाहा जङ्घाभ्यागस्वाहा भसदे स्वाहा शिखण्डेभ्यः स्वाहा बालदानाय स्वाहाण्डाभ्यागस्वाहा क्षेपाय स्वाहा रेतसे स्वाहा प्रजाभ्यः स्वाहा प्रजननाय स्वाहा पद्भ्यः स्वाहा शफेभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मागंसाय स्वाहा स्नावभ्यः स्वाहा स्थभ्यः स्वाहा मज्जभ्यः स्वाहाङ्गेभ्यः स्वाहा आत्मने स्वाहा सर्वस्मै स्वाहा। पार्श्वाभ्यागस्वाहा मध्यभ्यः स्वाहा षट् च पार्श्वाभ्यागस्वाहा मज्जभ्यः स्वाहा षट् पार्श्वाभ्यागस्वाहा मज्जभ्यः स्वाहा षट् अञ्जेताय स्वाहा आञ्जिसक्थाय स्वाहा शितिपदे स्वाहा शितिककुदे स्वाहा शितिरन्ध्राय स्वाहा शितिपृष्ठाय स्वाहा शित्यगंसाय स्वाहा पुष्पकर्णाय स्वाहा शित्योष्ठाय स्वाहा शितिभ्रवे स्वाहा शितिभसदे स्वाहा श्वेतानुकाशाय स्वाहाञ्जये स्वाहा ललामाय स्वाहा सितज्ञवे स्वाहा कृष्णैताय स्वाहा रोहितैताय स्वाहा रुणैताय स्वाहेदृशाय स्वाहा कीदृशाय स्वाहा तादृशाय स्वाहा सदृशाय स्वाहा विसदृशाय स्वाहा सुसदृशाय स्वाहा रूपाय स्वाहा सर्वस्मै स्वाहा। अञ्जेताय स्वाहाञ्जिसक्थाय स्वाहा शितिपदे स्वाहा शितिककुदे स्वाहा शितिरन्ध्राय स्वाहा शितिपृष्ठाय स्वाहा शित्यगंसाय स्वाहा पुष्पकर्णाय स्वाहा शित्योष्ठाय स्वाहा शितिभ्रवे स्वाहा शितिभसदे स्वाहा श्वेतानुकाशाय स्वाहाञ्जये स्वाहा ललामाय स्वाहा सितज्ञवे स्वाहा कृष्णैताय। शितिपृष्ठाय स्वाहा रोहितैताय स्वाहा रुणैताय स्वाहेदृशाय स्वाहा कीदृशाय स्वाहा तादृशाय स्वाहा सदृशाय स्वाहा विसदृशाय स्वाहा सुसदृशाय स्वाहा रूपाय स्वाहा सर्वस्मै स्वाहा। अंजेताय स्वाहाञ्जिसक्थाय स्वाहा शितिपदे स्वाहा शितिककुटे स्वाहा शितिरन्ध्राय स्वाहा शितिपृष्ठाय स्वाहा शित्यगंसाय स्वाहा पुष्पकर्णाय स्वाहा शित्योष्ठाय स्वाहा शितिब्रवे स्वाहा क्षितिभसदे स्वाहा श्वेतानुकाशाय स्वाहाञ्जये स्वाहा ललामाय स्वाहा सितज्ञवे स्वाहा कृष्णैताय स्वाहा रोगितैताय स्वाहा रुणैताय स्वाहेदृशाय स्वाहा कीदृशाय स्वाहा तादृशाय स्वाहा सदृशाय स्वाहा विसदृशाय स्वाहा सुसदृशाय स्वाहा रूपाय स्वाहा सर्वस्मै स्वाहा। रूपाय स्वाहा द्वे च। रूपाय स्वाहा द्वे च। रूपाय स्वाहा द्वे च। कृष्णाय स्वाहा श्वेताय स्वाहा विषङ्गाय स्वाहा सारङ्गाय स्वाहा रुणाय स्वाहा गौराय स्वाहा बभ्रवे स्वाहा नकुलाय स्वाहा रोहिताय स्वाहा शोणाय स्वाहा श्यावाय स्वाहा श्यामाय स्वाहा पाकलाय स्वाहा सुरूपाय स्वाहा अनुरूपाय स्वाहा विरूपाय स्वाहा सरूपाय स्वाहा प्रतिरूपाय स्वाहा शबलाय स्वाहा कमलाय स्वाहा पृश्नये स्वाहा पृश्निसक्थाय स्वाहा सर्वस्मै स्वाहा। कृष्णाय स्वाहा श्वेताय स्वाहा पिशङ्गाय स्वाहा सारङ्गाय स्वाहा रुणाय स्वाहा गौराय स्वाहा बभ्रवे स्वाहा नकुलाय स्वाहा रोहिताय स्वाहा शोणाय स्वाहा श्यावाय स्वाहा श्यामाय स्वाहा पाकलाय स्वाहा सुरूपाय स्वाहा अनुरूपाय स्वाहा विरूपाय स्वाहा सरूपाय स्वाहा प्रतिरूपाय स्वाहा शबलाय स्वाहा कमलाय स्वाहा पृश्नये स्वाहा पृश्निसक्थाय स्वाहा सर्वस्मै स्वाहा। कृष्णाय स्वाहा श्वेताय स्वाहा पिशङ्गाय स्वाहा सारङ्गाय स्वाहा रुणाय स्वाहा गौराय स्वाहा बभ्रवे स्वाहा नकुलाय स्वाहा रोहिताय स्वाहा शोणाय स्वाहा श्यावाय स्वाहा श्यामाय स्वाहा पाकलाय स्वाहा सुरूपाय स्वाहा अनुरूपाय स्वाहा विरूपाय स्वाहा सरूपाय स्वाहा प्रतिरूपाय स्वाहा शबलाय स्वाहा कमलाय स्वाहा पृश्नये स्वाहा पृश्निसक्थाय स्वाहा सर्वस्मै स्वाहा। कृष्णाय षट्चत्वारि षट्। कृष्णाय षट्चत्वारि षट्। कृष्णाय षट्चत्वारि षट्। ओषधीभ्यः स्वाहा मूलेभ्यः स्वाहा तूलेभ्यः स्वाहा काण्डेभ्यः स्वाहा वलिषेभ्यः स्वाहा पुष्पेभ्यः स्वाहा फलेभ्यः स्वाहा गृहीतेभ्यः स्वाहा गृहीतेभ्यः स्वाहा वपन्नेभ्यः स्वाहा शयानेभ्यः स्वाहा सर्वस्मै स्वाहा। ओषधीभ्यः स्वाहा मूलेभ्यः स्वाहा तूलेभ्यः स्वाहा काण्डेभ्यः स्वाहा वलिषेभ्यः स्वाहा पुष्पेभ्यः स्वाहा फलेभ्यः स्वाहा गृहीतेभ्यः स्वाहा गृहीतेभ्यः स्वाहा वपन्नेभ्यः स्वाहा शयानेभ्यः स्वाहा सर्वस्मै स्वाहा। ओषधीभ्यः स्वाहा मूलेभ्यः स्वाहा तूलेभ्यः स्वाहा काण्डेभ्यः स्वाहा वलिशेभ्यः स्वाहा पुष्पेभ्यः स्वाहा फलेभ्यः स्वाहा गृहीतेभ्यः स्वाहा गृहीतेभ्यः स्वाहा वपन्नेभ्यः स्वाहा स्वाहा शयानेभ्यः स्वाहा सर्वस्मै स्वाहा। ओषधीभ्यश्चतुर्विंशतिः। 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 वनस्पतिभ्यः स्वाहा मूलेभ्यः स्वाहा तूलेभ्यः स्वाहा स्कन्धोभ्यः स्वाहा शाखाभ्यः स्वाहा पर्णेभ्यः स्वाहा पुष्पेभ्यः स्वाहा फलेभ्यः स्वाहा गृहीतेभ्यः स्वाहा गृहीतेभ्यः स्वाहा वपन्नेभ्यः स्वाहा शयानेभ्यः स्वाहा शिष्टाय स्वाहातिशिष्टाय स्वाहा परिशिष्टाय स्वाहा सगंशिष्टाय स्वाहोच्छिष्टाय स्वाहा रिक्ताय स्वाहा रिक्ताय स्वाहा प्ररिक्ताय स्वाहा सगं रिक्ताय स्वाहोद्रिक्ताय स्वाहा सर्वस्मै स्वाहा। वनस्पतिभ्यः स्वाहा मूलेभ्यः स्वाहा तूलेभ्यः स्वाहा स्कन्धोभ्यः स्वाहा शाखाभ्यः स्वाहा पर्णेभ्यः स्वाहा पुष्पेभ्यः स्वाहा फलेभ्यः स्वाहा गृहीतेभ्यः स्वाहा गृहीतेभ्यः स्वाहा वपन्नेभ्यः स्वाहा शयानेभ्यः स्वाहा शिष्टाय स्वाहातिशिष्टाय स्वाहा परिशिष्टाय स्वाहा सगंशिष्टाय स्वाहोच्छिष्टाय स्वाहा रिक्ताय स्वाहा रिक्ताय स्वाहा प्ररिक्ताय स्वाहा सगं रिक्ताय स्वाहोद्रिक्ताय स्वाहा सर्वस्मै स्वाहा। वनस्पतिभ्यः स्वाहा मूलेभ्यः स्वाहा तूलेभ्यः स्वाहा स्कन्धोभ्यः स्वाहा शाखाभ्यः स्वाहा पर्णेभ्यः स्वाहा पुष्पेभ्यः स्वाहा फलेभ्यः स्वाहा गृहीतेभ्यः स्वाहा गृहीतेभ्यः स्वाहा वपन्नेभ्यः स्वाहा शयानेभ्यः स्वाहा शिष्टाय स्वाहातिशिष्टाय स्वाहा परिशिष्टाय स्वाहा सगंशिष्टाय स्वाहोच्छिष्टाय स्वाहा रिक्ताय स्वाहा रिक्ताय स्वाहा प्ररिक्ताय स्वाहा सगं रिक्ताय स्वाहोद्रिक्ताय स्वाहा सर्वस्मै स्वाहा। वनस्पतिभ्यः षट्चत्वारिंशत्। वनस्पतिभ्यः षट्चत्वारिंशत्। वनस्पतिभ्यः षट्चत्वारिंशत्। प्रजवं ब्रह्मवादिनः किमेष वा आप्त आदित्या उभयो प्रजापतिरन्वायन्निन्द्रो वै सदृङ्गिन्द्रो वै शिथिलः प्रजापतिरकामयतान्नादः सा विराडसावादित्योर्वाङ्भूतमामेऽग्निना स्वाहादिन्दद्भ्योऽञ्जेताय कृष्णायौषधीभ्यो वनस्पतिभ्यो विगुंशतिः। प्रजवं ब्रह्मवादिनः किमेष वा आप्त आदित्या उभयो प्रजापतिरन्वायन्निन्द्रो वै सदृङ्गिन्द्रो वै शिथिलः प्रजापतिरकामयतान् नादः सा विराडः सा वादित्योर्वाङ्भूतमामेऽग्निना स्वाहादिन्दद्भ्योऽञ्ज्येताय कृष्णायौषधीभ्यो वनस्पतिभ्यो विगुंशतिः। प्रजवं ब्रह्मवादिनः किमेष वा आप्त आदित्या उभयोः प्रजापतिरन्वायन्निन्द्रो वै। सदृङ्गिन्द्रो वै शिथिलः प्रजापतिरकामयता नादः सा विराडसावादित्योर्वाङ् भूतमामेऽग्निना स्वाहादिन्दद्भ्योऽञ्चेताय कृष्णाय औषधीभ्यो वनस्पतिभ्यो विगंशतिः। प्रजवं प्रजापतिर्यदछन्दो मन्ते हुवे सवाहमोषधीभ्यो द्विचत्वारिगुंशत्। प्रजवं प्रजापतिर्यदछन्दो मन्ते गुवे सभागमोषधीभ्यो द्विचत्वारिगुंशत्। प्रजवं प्रजापतिर्यदछन्दो मन्ते गुवे सभागमोषधीभ्यो द्विचत्वारिगुंशत्। प्रजवगं सर्वस्मै स्वाहा। प्रजवगुं सर्वस्मै स्वाहा। प्रजवगुं सर्वस्मै स्वाहा। ॐ बृहस्पतिरकामयत श्रन्मे देवादधीरन् गच्छेयं पुरोधामिति स एतं चतुर्विंशतिरात्रमवश्यत्तमाहरत्तेनायजत ततो वै तस्मै श्रद्धेवा अदधता गच्छत्पुरोधाय एवं विद्वागुंसश्चतुर्विंशतिरात्रमासते श्रद्धेभ्यो मनुष्या दधते गच्छन्ति पुरोधान् ज्योतिर्गौरायुरिति त्र्यहा भवन्ति यं वाव ज्योतिरन्तरिक्षं गौरसा वायुः। बृहस्पतिरकामयत श्रन्मे देवादधीरन् गच्छेयं पुरोधामिति स एतं चतुर्विंशतिरात्रमपश्यत्तमाहरत्तेनायजत ततो वै तस्मै श्रद्धेवा अदधथा गच्छत पुरोधाय एवं विद्वागुंसश्चतुर्विंशतिरात्रम् आसते श्रद्धेभ्यो मनुष्या ददते गच्छन्ति पुरोधां ज्योतिर्गौरायुरिति त्र्यः भवन्ति यं वावज्योतिरन्तरिक्षं गौरसा वायुः। बृहस्पतिरकामयत श्रन्मे देवादधीरन् गच्छेयं पुरोधामिति स एतं चतुर्विंशतिरात्रमपश्यत्तमाहरत्तेनायजत ततो वै तस्मै श्रद्धेवा अदधता गच्छत् पुरोधाय एवं विद्वागुंसश्चतुर्विंशतिरात्रमासते श्रद्धेभ्यो मनुष्या दधते गच्छन्ति पुरोधां ज्योतिर्गौरायुरिति त्र्यः भवन्ति यं वावज्योतिरन्तरिक्षं गौरसा वायुः। हिमानेव लोकानभ्यारोहन्त्यभिपूर्वं त्र्यः भवन्त्यभिपूर्वमेव सुवर्गं लोकमभ्यारोहन्त्यसत्रं वा एतद्यदछन्दो मय्यच्छन्दो मा भवन्ति तेन सत्रं देवता एव पृष्ठैरवरुन्धते पशून् छन्दो मैरोजो वै वीर्यं पृष्ठानि पशवश्छन्दो मा ओजस्येव वीर्ये पशुषु प्रतितिष्ठन्ति बृहद्रथन्तराभ्यायन्ति यं वावरथन्तरमसौ बृहदाभ्यामेव। इमानेव लोकानभ्यारोहन्त्यभिपूर्वन्त्यः भवन्त्यभिपूर्वमेव सुवर्गं लोकमभ्यारोहन्त्यसत्रं वा एतद्यदछन्दो मय्यच्छन्दो मा भवन्ति तेन सत्रं देवता एव पृष्ठैरवरुन्धते पशून् छन्दो मैरोजो वै वीर्यं पृष्ठानि पशवश्छन्दो मा वोजस्येव वीर्ये पशुषु प्रतितिष्ठन्ति बृहद्रथन्तराभ्यायन्ति यं वावरथन्तरमसौ बृहदाभ्यामेव। इमानेव लोकानभ्यारोहन्त्यभिपूर्वन्त्यः भवन्त्यभिपूर्वमेव सुवर्गं लोकमभ्यारोहन्त्यसत्रं वा एतद्यदछन्दो मय्यच्छन्दो मा भवन्ति तेन सत्रं देवता एव पृष्ठैरवरुन्धते पशूच्छन्दो मैरोजो वै वीर्यं पृष्ठानि पशवश्छन्दो मा। ओजस्येव वीर्ये पशुषु प्रतितिष्ठन्ति बृहद्रतन्थराभ्याः यन्तीयं वावरतन्तरमसौ बृहदाभ्यामेव यन्त्यथो अनयोरेव प्रतितिष्ठन्त्येते वै यज्ञस्य आञ्जसायनी श्रुतीताभ्यामेव सुवर्गं लोकं यन्ति चतुर्विंशतिरात्रो भवति चतुर्विंशतिरर्धमासाः संवत्सरः संवत्सरः सुवर्गो लोकः संवत्सर एव सुवर्गे लोके प्रतितिष्ठन्त्यथो चतुर्विंशत्यक्षरा गायत्री गायत्री ब्रह्मवर्चसं गायत्र्यैव ब्रह्मवर्चसमवरुन्धतेति रात्रावभितो भवतो ब्रह्मवर्चसस्य परिगृहीत्यै। यन्त्यथो अनयोरेव प्रतितिष्ठन्त्येते वै यज्ञस्याञ्जसायनी श्रुतीताभ्यामेव सुवर्गं लोकं यन्ति चतुर्विंशतिरात्रो भवति चतुर्विंशतिरर्धमासा संवत्सरः संवत्सरः सुवर्गो लोकः संवत्सर एव सुवर्गे लोके प्रतितिष्ठन्त्यथो चतुर्विंशत्यक्षरा गायत्री गायत्री ब्रह्मवर्चसं गायत्र्यैव ब्रह्मवर्चसमवरुन्धतेति रात्रावपितो भवतो ब्रह्मवर्चसस्य परिगृहीत्यै। यन्त्यतो अनयोरेव प्रतितिष्ठन्त्येते वै यज्ञस्याञ्जसायनी श्रुती ताभ्यामेव सुवर्गं लोकं यन्ति चतुर्विंशतिरात्रो भवति चतुर्विंशतिरर्धमासाः संवत्सरः संवत्सरः सुवर्गो लोकः संवत्सर एव सुवर्गे लोके प्रतितिष्ठन्त्यथो चतुर्विंशत्यक्षरा गायत्री गायत्री ब्रह्मवर्चसं गायत्र्यैव ब्रह्मवर्चसमवरुन्धतेति रात्रावभितो भवतो ब्रह्मवर्चसस्य परिगृहीत्यै। असावायुराभ्यामेव पञ्चचत्वारिंशच्च असावायुराभ्यामेव पञ्चचत्वारिंशच्च असावायुराभ्यामेव पञ्चचत्वारिंशच्च यथा वै मनुष्याः यथा वै मनुष्याः यथा वै मनुष्याः।